ଚୂଡ଼ାମଣି। आपको मौसी को बुला के लाओ। आसन को प्रणाम करिए, हाथ हटाइए, आसन को प्रणाम करिए। पृथिवी त्वया धृता लोका देवी त्वं विष्णुनाधिता त्वं चाधाराय मां देवी पवित्रं कुरु चासनं मह। रक्षा सूत्र कहूँ रखे रहे हो, खुला रखना है। कौन वाला? हाथ में पैसा ले लिया, निकाल के आप झोला रख लिया ही। हाँ कि ना कोनो गलत बात कही तो निकाल के झोला धइ ले। एन बद्धो बलि राजा दानवेन्द्र महाबला तेन त्वां प्रतिबन्धनामि रक्षे माचल माचल। धर्म देहि बलं देहि सुख समृद्धिं देहि आरोग्यमस्तु कल्याणमस्तु दीर्घायुमस्तु लक्ष्मीं भूयात् सर्वदा लक्ष्मीं तिष्ठति। धन धान्य पितरस्तु कुलवृद्धस्तु चिरारस्तु सुखे पादु संभव। ठीक है, यजमान कमजोर ना है। बैठ जाओ, बैठ जाओ, बैठ जाओ। समझा? पवित्री धारण आम पवित्र सदा वज्र सत्वा प्रसन्नां चित्रेण पवित्रेण सूर्यस्मभि तसदे पवित्रपते पवित्रपूतज्जत कामः पुने तच्चकेयं माह। अथ भगवान् धर्मः स्वस्तेन मङ्गलपाठः। फूलक्षतहस्तो गृहीत्वा हाथ जोड़ के भगवान का ध्यान करो। जो मन में इच्छा हो प्रभु से बोलिए, माता जी से बोलिए, जो इच्छाएं हो व्यक्त की प्रकट कीजिए। ओम हरे ससेना इंद्रा वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु पृथिदस्व मरुतः कृष्णमातरा शुभं वैनो विदधे सुजगमया अग्निरजिह्वा मनवः सूरचक्षसो विश्वे नो देवाय यवसागमन्ये भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्जत्राः त्रैरङ्गैस्तुष्टवाग्गङ्ग सोमसविनः सरस्वतीनः सुभगा मयस्करत् तन्नो वातो मयो भुवातभिषुचन्दन्माता पृथिवी ततपिता देहु तद्ग्रावणः सोमसुतो मयो भुवात तमीशानं जगतस्त उपधिन्यं जिनमाहुसे महे वयं पुंखानो यथा वेदसावसर्गे आयुर्दब्धाः स्वस्त्येवं देहु शान्तिरन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्ति प्रोपदयः शान्तिरवनस्पतयः शान्ति विश्वे देवाः शान्तिर्ब्रह्म शान्ति सर्वागुं शान्तिः शान्तिरेव शान्ति सामः शान्तिरेधि यतो यदा समीहते ततो नो अभयं कुरु तन्नः प्रजाभ्यो अभयं नः पशुभ्यो न विश्वानि देवा सवतुर्दुरितान परासुवजदभाद्रं तन्नासु। ॐ शान्तिः शान्तिः सुशान्तिर्भवतु सर्वा अरिष्ट शान्तिर्भवतु। मङ्गलानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधपतिं हवामहे ततो ममयाहमजानि त्वं जगदम्ब अम्बे अम्बिके अम्बालिके नमानि कश्चन सत्सदा सुभद्रिकां काम्पेलवासनिं महा। ॐ मंगलतये नमः। चलो ठीक से फूल डाल 1 ग्राम। मंगल पाठ, भगवान का ध्यान करिए। आम समुखाश्च दंताश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि आपणे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्मै न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अभिषिक्तार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरं तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरे। तदेव लग्नं सुग्नं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते श्रीकृष्णामे। लाभास्तेषां जयस्तेषां कृतस्तेषां पराजयः तेषामिन्दीवरस्याम हृदयस्थो जनार्दनः। यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्श्रीयोर्भूतिर्ध्रुवाणि तिरुमतिर्ममः। अनन्या चिन्तयन्तो मा जना परुपास्ते तेषां नित्ययुक्तानां योगक्षेमं वाहम्याम्। अस्मिन् सकल कल्याणं भाजनं यत्र जायते पुरुषं तं जं नित्यं प्रजामि शरणं मरे। सर्वेषु आरम्भकार्येषु त्रयस्ते भुवनेश्वरः देवादिचन्दुना सिद्धिं ब्राह्मणो साञ्जनार्दनः। विश्वेशं माधवं दण्डे दण्डपाणिं च भैरवं वन्दे काशी गुहां गङ्गा भवानी मणिकर्णिकां। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुर्भानुं ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यादो सर्वकार्यसिद्धे यजमान कार्यार्थ सिद्धये श्रीमन्महागणाधिपतये नमः। खाली चावल रखो। चलिए दो दो दाना बाएं हाथ रखिए, दाहिने हाथ से दो दो दाना छुड़िए। ओम श्रीमन्महागणाधिपतये नमः। ओम लक्ष्मीनारायणाभ्यां नमः। ओम उमामहेश्वराभ्यां नमः। ओम वाणी हिरण्यगर्भाभ्यां नमः। ओम सजीपुराजाभ्यां नमः। ओम मातृपितृचरणकलाभ्यो नमः। ओम विष्णुदेवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्रामदेवताभ्यो नमः। ओम स्थानदेवताभ्यो नमः। ओम वासुदेवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो तीर्थेभ्यो नमः। ओम ऋद्धि सहिताय शुभ लाभ सहिताय श्रीमन्महागणाधिपतये नमः। अथ संकल्पः, संकल्प लीजिए।